ఓం శ్రీ గురుభ్యో నమః. శ్రీ గణేశాయ నమః. శ్రీ సరస్వత్యై నమః. ఓం శోధితస్వాదిరిక్తాని సూర్యనందాత్మభావితం సూర్యనారాయణాకారం నౌమి చిత్సూర్యవైభవం. అస్య శ్రేయాదిత్యహృదయస్తోత్రమగామంత్రస్య అగస్త్యో భగవాన్ ఋషిగీం అనుష్టుప్ఛందగా ఆదిత్యమండలాం పరవర్తి పరమాత్మా దేవతా సకల విఘ్న నివారణ పూర్వక సర్వాభీష్టసిద్ధ్యర్థే జపే వినియోగగా. ఓం తదో యుక్తః పరిశ్రాంతం సమరే చిందయా స్థితం రావణం చాక్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం తైవ సమాగమ్య ద్రష్టుమప్యాగతోరణం ఉపాగమ్య బ్రవీద్రామం అగస్త్యో భగవాన్ ఋషిగీం రామ రామ మహాబాహో శృణు గుహ్యం సనాతనం ఏన సర్వానరీన్ వత్స సమరే విజయిష్యసి. ఆదిత్యహృదయం పుణ్యం సర్వశత్రువినాశనం జయాపకం జపేన్నిత్యం అక్షయ్యం పరమం శివం. సర్వమంగళమాంగళ్యం సర్వపాపప్రణాశనం చింతాశోకప్రశమనం ఆయుర్వర్ధనముత్తమం. రశ్మిమందం సముద్యందం దేవాసురనమస్కృతం పూజయస్వ వివస్వందం భాస్కరం భువనేశ్వరం. సర్వదేవాత్మకో ఈశ తేజస్వీ రశ్మిభావనగ ఏష దేవాసురగణాన్ లోకాన్ పాదికవస్తిభిః. ఏష బ్రహ్మాచ్చ విష్ణుశ్చ శివస్కంద ప్రజాపతిః. మగేంద్రో ధనదఃకాలో యమः సోమో హ్యపాంపతిః. పితరో వసవः సాత్య యస్మినౌ మరుదో మనుః. వాయుర్వగ్ని ప్రజా ప్రాణ ఋతుకర్తా ప్రభాకరక. ఆదిత్యः సవితా సూర్యः కః పూషా కపస్తిమాన్. సువర్ణశతృశో భాను స్వర్ణరేతా దివాకరక. హరితస్వः సహస్రార్చి సప్తసప్తిర్మరీచిమాన్. తిమిరోన్మదనः శంభుస్త్వష్టా మార్తాండ అంశుమాన్. హిరణ్యగర్భः శిశిరస్తపనో భాస్కరో రవిః. అగ్నిగర్భోదితే పుత్రः శన్గः శిశిరనాశనః. వ్యోమనాదస్తమో భేది రుక్యజుర్సామపారకః. గణవృష్టిరపామిత్రో వింధ్యవీధి ప్లవంగమగ. ఆదపి మండలీ మృత్యు పింగళः సర్వదావనగ. కవిర్విశ్వో మగాదేజ రక్తः సర్వపవోద్భవగ. నక్షత్రక్రకతారాణమదిపో విశ్వభావనగ. తేజసామపి తేజస్వీ ద్వాదశాత్మన్నమోऽస్తు తే. నమః పూర్వాయ గిరయే పశ్చిమాయాద్రయే నమః. జ్యోతిర్గణానాం పదయే దినాధిపతయే నమః. జయాయ జయభద్రాయ హరియశ్వాయ నమో నమః. నమో నమః సహస్రాంశో ఆదిత్యాయ నమో నమః. నమ ఉగ్రాయ వీరాయ సారంగాయ నమో నమః. నమః పద్మప్రబోధాయ మార్తాండాయ నమో నమః. బ్రహ్మే చానాచ్యుదేశాయ సూర్యాయాదిత్యవర్చసే. పార్శ్వదే సర్వపక్షాయ రౌద్రాయ వపుషే నమః. తమోఘ్నాయ హిమఘ్నాయ శత్రుఘ్నాయ అమిదాత్మనే.
पृथक्नग्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकरावाय वग्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे। नाशयत्तेष वैभूतं तदेव सृजति प्रभुः। पायत्ते सतपत्तेष वर्षत्ते स गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च बलं चैवाग्निहोत्रिणां। वेदाचक्रतुवैश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। एनमावत्सु कृच्छ्रेषु गान्धारेषु पयेषु च। कीर्तयन् पुरुषः कच्चिन्नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तथागस्त्यो जगामच्च यदागतम्। एतच्छ्रुत्वा मगादेजा नष्टशोः भवत्तदा। तारयामास सुग्रीतो राघवप्रयदात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराज्यं यशुषिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम्। सर्वयत्तेन मगधा वदेदशत्रुतोऽभवत्। अधरविरवतन्निरीक्ष्य रामं मुदितमना परमं प्रकृष्ट्यमानः। निशिशरपदि संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति श्रीमद्रामायणे युद्धकाण्डे आदित्यहृदयम्। ॐ श्री गुरुभ्यो नमः। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। ॐ शोधितस्वादिरिक्तानि सूरिनन्दात्मभाविदं। सूर्यनारायणागारं नौमि चित्सूर्यवैभवम्। अस्य श्रीयादित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप्छन्दः। आदित्यमण्डलाम्बरवर्ती परमात्मा देवता। सकलविघ्ननिवारणपूर्वक सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैः समाहम्य द्रष्टुमप्यागतो रणम्। उपागम्याब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्। जयाभगं जपेन्नित्यम् अक्षय्यं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्दं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्दं भास्करं भुवनेश्वरं। सर्वदेवात्मको हेश तेजस्वी रश्मिभावनक। एष देवासुरगणान् लोकान् पादिगवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः। महेन्द्रो तनतः कालो यमः सोमो ह्यपाम्पतिः।
पितरो वसवः सात्या यश्विनौ मरुदो मनुः वायुर्वग्निप्रजा प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः कः पूषा कपस्तिमान् सुवर्णसदृशो भानु स्वर्णरेता दिवाकरः हरितस्वः सहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुस्त्वष्टामार्ताण्ड अंशुमान् हिरण्यगर्भस्य शिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः सनकस्य शिरनासनः व्योमनादस्तमो भेदिरुक्यजुर्सामपारगः गणवृष्टिरपां मित्रो विन्द्यवीधिप्लवङ्गमः आदपि मण्डली मृत्यु पिङ्गलः सर्वदापनः कविर्विश्वो मगादेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हरियश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रपोताय मार्ताण्डाय नमो नमः ब्रह्मे चानच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय अमितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्ते सदपत्तेष वर्षत्ते स गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च बलं चैवाग्निहोत्रिणां वेदाचक्रतु वै चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु गान्धारेषु पयेषु च कीर्तयन् पुरुषः कच्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगामच्च यदा गतम् एतच्छ्रुत्वा मगादेजा नष्टशोः भवत्तदा तारयामास सुप्रीतो राघवप्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वादु परं हर्षमवाप्तवान् त्रिराज्यं यशुषिर्भूत्वा तनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्तेन मगधा वदेदर्शधृतोऽभवत् अदरविरवदन्निरीक्ष्य रामं मुदितमना परमं प्रपुष्ट्यमानः निशिशरपदि संशयं विदित्वा सुरगणमत्यगतो वजस्त्वरेति इति श्रीमद् रामायणे युद्धकाण्डे आदित्यहृदयम् ओम श्री गुरुभ्यो नमः श्री गणेशाय नमः श्री सरस्वत्यै नमः ओम सोदितस्वादिरिक्दारिं सूर्यनन्दात्मभावितं सूर्यनारायणागारं नौमि जित्सूर्यवैभवम्
अस्य श्रेयादित्यहृदयस्तोत्रमगामन्त्रस्य अगस्त्यो भगवान् ऋषिकीम् अनुष्टुप्छन्दः आदित्यमण्डलां परवर्ती परमात्मा देवता सकलविघ्ननिवारणपूर्वक सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ तदो युद्धपरिश्रान्तं चमरे चिन्तया स्थितं रावणं चाक्रदो दृष्ट्वा युद्धाय समुपस्थितं तैव समागम्य द्रष्टुमप्यागतो रणम् उपागम्य ब्रवीत् रामम् अगस्त्यो भगवान् ऋषिकीम् राम राम महाबाहो शृणुगुप्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावगं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्दं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्दं भास्करं भुवनेश्वरं सर्वदेवात्मको केशतेजस्वी रश्मिपावनग एष देवासुरगणान् लोकान् पादिकवस्तिभिः एष ब्रह्माच्च विष्णुश्च शिवस्कन्दप्रजापतिः मगेन्द्रो धनदः कालो यमसोमो ह्यपाम्पतिः पितरो वसवः साध्या यश्विनौ मरुदो मनुगो मायुर्वग्निप्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा कपस्तिमान् सुवर्णशत्रुशो भानु स्वर्णरेता दिवाकरः हरितस्वः सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः सन्गः शिशिरनाशनः व्योमनादस्तमो वेदी रुक्त्यजोस्सामपारगः गणवृष्टिरपामित्रो विन्द्यवीदी प्लवङ्गमग आदपि मण्डली मृत्यो पिङ्गलः सर्वदावनग कविर्विश्वो मगादेजा रक्तः सर्वभवोद्भवग नक्षत्रग्रगदाराणामधिपो विश्वभावनग तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेचानच्युतेशाय सूर्यायादित्यवर्चसे पार्श्वदे सर्वपक्षाय रौद्राय वपुषे नमः तमोघ्नाय किमग्नाय शत्रुघ्नाय अमितात्मने कृतघ्नाय देवाय ज्योतिषां पदये नमः तप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमो विनिघ्नाय रवये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष कवस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष एवाग्निहोत्रं च बलं चैवाग्निहोत्रिणां वेदाचक्रतु वै चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मावत्सु कृच्छ्रेषु गान्धारेषु भयेषु च कीर्तयन् पुरुषः कच्चिन्नावसेदधि राघव
पूजयस्वैनमेगाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् च ने महाभागो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगामच्च यदा गतम् एतच्छ्रुत्वा मगाधेजान्नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयदात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराज्यं यशुषिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्तेन मगधा वदेतस्य धृतोऽभवत् अधरविरवदन्निरीक्ष्य रामं मुदितमना परमं प्रकृष्ट्यमानग निशिशरपदि संशयं विदित्वा सुरगणमत्यगतो वजस्त्वरेति इति श्रीमद्रामायणे युद्धकाण्डे आदित्यहृदयं